श्रीमद्भगवद्गीतायाः पाठारम्भ। ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यास ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्समम् पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविधये वसिष्ठाय नमो नमः। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अबाललोचनः शम्भुर्भगवान् बादरायणः। अथ चतुर्थोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञाननं ज्ञानमुत्तमं यज्ञत्वा मुनयः सर्वे परं सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। मम योनिमहद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मृतयः सम्भवन्ति जाः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता। सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्यन्ति महाबाहो देहदेहिनामव्ययम्। तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्याति ज्ञानसंगेन चानघ। रजोरागात्मकं विद्धि तृष्णासंगसमुद्भवं तन्निबध्याति कौन्तेय कर्मसंगेन देहिनम्। तमस्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्याति भारत। सत्वं सुखे संचयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयतुता। रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा।
सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या विवृद्धसत्त्वमित्युत लोभ प्रवृत्तिरारम्भ कर्मणामसमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाश प्रवृत्तिश्च प्रमादमोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्य प्रवृद्धे तु प्रलय जाति देहभूत ततो तमविदं लोका नमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गी सुजायते तथा प्रलीनस्तमसि मूढजोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखमज्ञानं तमसः फलं सत्त्व संजायते ज्ञानं रजसो लोभ एव च प्रमादमोह तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जघन्य गुणभूतिस्ता अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेति मध्वांसोऽधिगच्छति गुणान् तानतात्यन्त्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तो मृतमश्नुते अर्जुन उवाच केलिङ्गै स्त्रीन् गुणानेता नतीतो भवति प्रभो किमाचर कथं चैतां स्त्रीन् गुणानति वर्तते श्री भगवान उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीन वदासीन गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव जवतिष्ठति निङ्गते समदुःखः सुख स्वस्थः समलोष्ट्रस्मकाञ्चनः स्तुल्य प्रिया प्रियो धीर स्तुल्य निन्दात्मसंस्तुतिः मानपमानयो स्तुल्य मित्रारिपक्षयोः सर्वारंभ परित्यागी गुणातीतः सौच्यते मांच जो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठा ममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च
इति श्रीमहाभारते शतसहस्रं संहितायां वैयासिक्यं भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्याय। भीमस्यापि रणे भङ्गो मुनेरापि मतिभ्रमा यदि शुद्धमशुद्धं वा मम दोषं न विद्यते। नमो ब्रह्मण देवाय गो ब्राह्मणहिताय च यगधीताय कृष्णाय गोविन्दाय नमो नमः। ॐ रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतया पतये नमः। मुखं करोति वाचालं बङ्गुलङ्घयते गिरिं यत्रूपतमं वन्दे परमानन्दमाधव। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्।